सर्वेषां स्वागतं। प्रार्थनया वयम् आरम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला, या शुभ्रवस्त्रावृता, या वीणावरदण्डमण्डितकरा, या श्वेतपद्मासना, या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता, सा मां पातु सरस्वती भगवती विश्वेशजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमामाद्या जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां चाद्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिः प्रदां शारदाम्। सर्वे आगतानां स्वागतं व्याहरामि। पञ्चदशदिनेभ्यः नमस्कारः। पञ्चदशदिनेभ्यः अवकाशः मम स्वास्थ्यकारणेन अभवत्। अहं क्षन्तव्यः। इदानीम् अहं प्रयतिष्ये यत् प्रतिवर्गे श्लोकत्रयं वयं स्वीकर्तुं शक्नुमः। अद्य न, परन्तु आगामि वर्गतः वयम् आरम्भं कुर्मः। प्रतिवर्गे श्लोकत्रयं वयं पठिष्यामः। अस्तु तर्हि गतवर्गे अस्माभिः 26तमः तथा 27तमः श्लोकयोः अध्ययनं कृतम्। अहं शेर् करोमि। किञ्चित् तस्य रिविजनमपि भवेत्। सर्वे द्रष्टुं शक्नुवन्ति वा? आम् भ्राता। अस्तु। 26तमे कविः किं वदति? दुदोहगां स यज्ञाय सस्याय मघवादिवं सम्पद्विनिमयेनोभौ दधतुर्भुवनद्वयम्। अस्मिन् श्लोके कवि नरेन्द्र देवेन्द्रयोः सम्बन्धः वर्णयति। कीदृशः सम्बन्धः आसीत् तयोः मध्ये? अस्माभिः पूर्वं पठितं यत् तेषां कृपया म्यूट् भवन्तु। तेषां रथ मार्गाणि स्वर्गपर्यन्तमासन्। आनाकरथवर्त्मनां ते सर्वे रघवः सन्ति। अतः ते स्वर्गं प्रति रथं स्वीकृत्य प्रभवन्ति स्म। स्वर्ग इन्द्राय तस्य यदि सहायं प्रददाय पुनः पृथिवीं प्रति आगच्छति। अतः ते किं कुर्वन्ति? अत्र श्लोके वर्णितः अस्ति कथं तयोः मध्ये सम्बन्धः आसीत्। दुदोह गां स यज्ञाय, सः इत्युक्ते अत्र दिलीपः, सस्याय मघवादिवं, मघवा इत्युक्ते इन्द्रः, दिवम् इत्युक्ते स्वर्ग नाकः। प्रथमं पादे किं लिखितं? सः गां यज्ञाय दोग्धी, अतः दुदोह गोदोहनं कृतम्। परन्तु सः तु राजा, किमर्थं गां दोग्धी इति अस्माकं मनसि प्रश्नः स्यात्। परन्तु अस्मिन् अर्थे गो इति शब्दस्य अपरः अर्थः कर्तव्यः, पृथिवी इति। सः पृथ्वीपति राजा दिलीपः, अतः पृथ्वीं सः दोग्धी इति वयं वक्तुं शक्नुमः। दोग्धी इत्युक्ते किम्? तस्याः सम्पदा
सः यागादिकं कारयति स्म। सर्वत्र तस्य राज्ये से यागादिकं कारयति। पृथिव्याः सम्पदः यथा वयं चिन्तयामः यत् काष्ठानि भवति, धनधान्यादीनि भवति, घृतं दुग्धम्, एते सर्वैः पृथिव्याः सम्पदः भवति। तैः सर्वैः सः यागं कारयति। किमर्थं कारयति? किमर्थं ध्वनिः न आयति वा? किमर्थं? ध्वनिः सम्यक् किमर्थं? महोदय ध्वनिः सम्यक् अस्ति। अस्तु। किमर्थं यागं कारयति? यदा देवाः प्रीणयतु, देवाः तोषयन्तु। यदा देवाः तोषयन्ति चेत् पृथिव्याः अपि उपकारः भवति। देवाः तुषिताः सन् ते आशिषः यच्छन्ति। कथम् आशिषः यच्छन्ति? वर्षारूपेण अमृतं वर्षयति। अस्माकं कृते यदा वयं पश्यामः यत् स्वर्गे अमृतम् इति तस्य सम्पदा अस्ति, परन्तु अस्माकं कृते जलमेव अमृततुल्य एव भवति। अस्माकं जीवनं यदा जलं न भवति तर्हि न सम्भवति। अतः अस्माकं कृते तु जलमेव अमृततुल्य भवति। अतः अस्मिन् श्लोके कविः किं वक्तुम् इच्छति? देवेन्द्रः इत्युक्ते दिलीपः, देवेन्द्रः इत्युक्ते राजा इन्द्रः, नरेन्द्रः इत्युक्ते नराणां श्रेष्ठः दिलीपः। अनयोः सम्बन्धः सम्पद् विनिमयेन। तयोः सम्पदः कथम् आसीत्? यथा वनस्पतयः काष्ठादीनि ये अग्नौ होतारः जुह्वति, अनन्तरं ज्ञानमपि धनं भवति। ये होतारः वेदमन्त्रोच्चारणं कुर्वन्ति, याग कथं सम्पत् सम्यक् विधि अनुसृत्य भवेत्, यथा विधि हुताग्नीनाम् अस्माभिः पूर्वं पठितम्। अतः पृथिव्याः सम्पदा सः यागं कारयति, इन्द्रलोकं पोषयति। इन्द्रः वृष्टिं प्रदाय सस्यानि अपि संवर्ध्य भूलोकं पोषितवान्। यदा वर्षः भवति, सस्यानि वर्धन्ते, वृक्षाः वर्धन्ते, धनधान्यादीनि वयं तस्य सम्यक् संवर्धनं भवति। एवं परस्परम् इन्द्रः दिलीपः च मिलित्वा भूलोकं स्वर्गं च पोषितवन्तौ इति अर्थः। अस्माभिः केचन श्लोकाः अपि श्लोकान् अपि दृष्टवन्तः, परन्तु इदानीं विस्तारेण न पठिष्यामः, यतोहि अस्माभिः पूर्वं समाप्तम्। दिलीपः पृथ्वीतः यागादिकं कृत्वा इन्द्रं सन्तोषितवान् अथवा देवां सन्तोषितवान्। इन्द्रः महोदय कृपया म्यूट् भवन्तु। इन्द्रः वृष्टिं प्रदाय धनादिकं वर्धयित्वा दिलीपं पोषितवान्। सम्पदः विनिमयेन, अद्य सम्पदः विनिमयः षष्ठी तत्पुरुषसमासः भवति। भुवनद्वयं तौ पोषितवन्तौ। दिलीपः अपि भूलोकं पोषितवान्, देवेन्द्रः अपि स्वर्गलोकं पोषितवान् इति अर्थः। इदानीं 27तमः श्लोकः किं वदति?
भवन्तः सर्वे द्रष्टुं शक्नुवन्ति खलु इति मन्ये। आं महोदय। महोदय न किलानुययुस्तस्य राजानो रक्षितुर्यशः व्यावृत्ता यत्परस्वेभ्यः श्रुतौ तस्करता स्थिता। ये अन्य राजानः सन्ति ते तस्य दिलीपस्य तस्य रक्षितुः दिलीपस्य यशः न अनुययुः न अनुकृतवान्, तस्य अवगमनं न कृतवान्। किमर्थं ते न शक्तवन्तः। किमर्थं राजा ये दण्ड्यान् सम्यक् दण्डं विदधाति। अस्माभिः पूर्वस्मिन् कस्मिंश्चित् श्लोके अस्माभिः दृष्टं। स्थित्ये दण्डयतो दण्ड्यान् परिणेतुः प्रसूतये इति कश्चित् श्लोकः आसीत्। तथा ते सम्यक् दण्डं विदधाति। तस्य राज्ये चोरी अथवा तस्करता केवलं नाममात्रमेव आसीत्। तस्य व्यावहारिकस्वरूपं न केनपि दृष्टः। अतः अन्य राजानः कॉम्पिटिशन अपि न कर्तुं पारयन्ति। अस्तु। तथावत् यदा राजा दिलीपः यथा दण्डविधानं कुर्वन् आसीत्, तादृशमेव अन्य कोऽपि राजा तस्मिन् राज्ये सम्यक् शासनं न कर्तुं पारयति स्म इति अर्थः। अतः तस्य राज्ये तस्करता इत्युक्ते चौर्यं केवलं नाममात्रमेव आसीत्। यत् तस्करता इति कश्चित् शब्दः अस्ति, परन्तु इतोपि अधिकं किमपि न। व्यावहारिकस्वरूपेण तस्य कोऽपि अर्थं न आसीत् इति अर्थः। कृपया म्यूट् भवन्तु, तर्हि मम कृते अपि किञ्चित् सरलः भवति। न किलानुययुस्तस्य राजानो रक्षितुर्यशः व्यावृत्ता यत्परस्वेभ्यः श्रुतौ तस्करता स्थिता। एतयोः श्लोकयोः मध्ये किमपि प्रश्नः अस्ति चेत् प्रष्टव्यः। अनन्तरं अद्यतन श्लोकद्वयं वयं स्वीकुर्मः। कोई क्वेश्चन है, कोई नहीं समझ में आया है इसमें कोई, तो आप पूछ सकते हैं। तो आज के 2 श्लोक हम लोग देंगे। कोई प्रश्न है किसी के पास? तर्हि अद्यतन श्लोक 28तमः श्लोकः। दिलीपस्य रागद्वेषो अपि न आस्ताम् इति अस्य श्लोकस्य अर्थः। सर्वान् समदृष्ट्या सः पश्यति स्म। द्वेष्योऽपि सम्मतशिष्टः तस्यार्थस्य यथौषधम् त्याज्यो दुष्टः प्रियोऽप्यासी अङ्गुलीवोरगक्षता। पुनः एकवारं। द्वेष्योऽपि सम्मतशिष्टः तस्यार्थस्य यथौषधम् त्याज्यो दुष्टः प्रियोऽप्यासी अङ्गुलीवोरगक्षता। कोऽपि वक्तुम् इच्छति वा? आदौ एकवारम् उच्चारणं करणीयम् इति मन्ये। अहं करोमि। हाँ, दक्षा भगिनी कृपया वदतु। अहम् एकवारं वदामि, भवती अनुवदतु। अस्तु। द्वेष्योऽपि सम्मतशिष्टः द्वेष्योऽपि सम्मतशिष्टः द्विवारं। द्वेष्योऽपि सम्मतशिष्टः तस्यार्थस्य यथौषधम् तस्यार्थस्य यथौषधम्। एकवारं पुनः। तस्यार्थस्य यथौषधम्
द्वेष्योऽपि सम्मतः शिष्टः तस्यार्थस्य यथौषधम्। द्वेष्योऽपि सम्मतशिष्टः तस्यार्थस्य यथौषधम्। सम्मतशिष्टः, सम्मतशिष्टः यथा विसर्गस्य षकार भवति अत्र, तर्हि तस्य उच्चारणं सम्यक् भवेत्। सम्मतशिष्टः, सम्मतशिष्टः शिष्टः। त्याज्यो दुष्टः प्रियोऽप्यासीत्। त्याज्यो दुष्टप्रियोऽप्यासीत्। त्याज्यो दुष्टः प्रियोऽप्यासीत्। त्याज्यो दुष्टप्रियोऽप्यासीत्। अङ्गुलीवोरगक्षता। अङ्गुलीवोरगक्षता। त्याज्यो दुष्टः प्रियोऽप्यासीत् अङ्गुलीवोरगक्षता। त्याज्यो दुष्टप्रियोऽप्यासीत् अङ्गुलीवोरगक्षता। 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 उत्तमम्। भवती पदच्छेदं कर्तुं शक्नुवन्ति वा? आम्। अहं करोमि। द्वेष्यः दक्षा अपि भगिनी। अन्य द्वेष्यः अपि पदद्वयं भवति अत्र। वदतु। द्वेष्यः अपि विसर्गस्य उत्वं भवति। पूर्वरूप सन्धि। सन्धि अनन्तरं वयं पश्यामः, आदौ पदच्छेदं करोतु। द्वेष्यः अपि सम्मतः शिष्टः तस्य अर्थस्य तस्य आर्तस्य यथा औषधं त्याज्यः दुष्टः प्रियः अपि आसीत् अङ्गुलीवः। अंगुली इव। अच्छा अंगुली इव ओरगक्षता। यदा अकार अस्ति अनन्तरम् उकार भवति तर्हि न भवति खलु, अत्र गुणसन्धिः अस्ति, पश्यतु ध्यानेन। उर्गक्षत। अंगुली इव उर्गक्षता, उर्गक्षता। अस्तु, वयं पश्यामः सन्धयः। रीटा भगिनी सन्धयः वदतु कृपया। द्वेष्यः अपि विसर्गस्य उत्वं एवं गुणसन्धि ओ द्वेष्यो सम्मतः। अनन्तरम् इतोपि अधिकम् एकम् अस्ति। पूर्वरूपसन्धि। पूर्वरूप अहं न जानामि। पूर्वरूप द्वेष्यो अपि विसर्ग अकारस्य अवग्रह अभवत्। अकारस्य अवग्रह। आम्। सम्मतः शिष्टः तस्याः अत्र अस्ति, पश्यतु। शिष्टस्तस्य। शिष्टः तस्य। अनयोः मध्ये का सन्धि भवति? विसर्गस्य सकार। विसर्गस्य सकारादेशः। इदानीं तस्य आर्तस्य, अत्र पश्यतु, अत्र पदच्छेद पश्यतु भवन्तः। तस्य आर्तस्य आम्।
वृद्धि सवर्णे दीर्घ। उत्तमं। तस्यार्थस्य सवर्ण दीर्घ संधिः। हाँ, तत्र पुनः यथा यथा औषधम गुण संधि। कथं गुणसन्धिः आगच्छति? आ अधिकम औ। औ अस्ति चेत् हाँ, औ वृद्धि गुण वृद्धि अरे भवेत् वा? वृद्धि संधि, वृद्धि संधि। यथौषधं यथा अधिकम् औषधं वृद्धि संधिः। कर्तयामि। त्याज्यः विसर्गस्य उकार एवं गुणसन्धि त्याज्यो। किमर्थं विसर्गस्य उकार गुणसन्धिः भवति? केन कारणेन? उकारस्य तस्य कारणं किं? भवती सम्यक् एव उक्तवती, परन्तु हाँ। विसर्गस्य उत्वं गुणादेशः कथम् अभूत्? Why we have given a visarga sandhi here? विसर्गस्य परे उकार भवति। उकार कुत्र अस्ति अत्र? दुष्ट दुष्टः। तर्हि मृदुव्यञ्जन मृदुव्यञ्जन हाँ, मृदुव्यञ्जनस्य उकार भवति। ओकार मृदुव्यञ्जन। मृदुव्यञ्जनस्य उकार न भवति, न। विसर्गस्य परे यदा विसर्गस्य मृदुव्यञ्जनं परे भवति, मृदुव्यञ्जन, अतः ओकार उकार। विसर्गस्य लोपः भवति। लोपः न भवति भगिनी, विसर्गस्य उत्वं भूत्वा गुणादेशः भवति। त्याज्यो दुष्टः। अनन्तरं दुष्टः प्रियः प्यासी। अनयोः मध्ये अपि सन्धिः अस्ति। दुष्टः अधिकं प्रियः। दुष्टः अधिकं प्रिय सन्धि नास्ति। दुष्टः प्रिय अस्ति अस्ति अस्ति, ध्यानेन पश्यन्तु। प्रियः परे प्रियः इदानीम् आवश्यकं नास्ति, दुष्टः प्रियः। उपद्मानी आवास विसर्गस्य उपद्मानीय। उपद्मानी। कर्तनं त्यजतु इदानीम्, अनन्तरं कर्तनं कुर्वन्तु। प्रियः दुष्टः प्रियः अपि आसीत्। प्रियः अधिकम् अपि। विसर्गस्य परे अकार भवति, अतः ओकार। अरे करेक्ट। हाँ, प्रियो ओकार डायरेक्ट न भवति। आदौ किं भवति? विसर्गस्य उत्वं भवति, विसर्गस्य उत्वं गुणादेशः भवति, अनन्तरं पूर्वरूपसन्धि भवति। अनन्तरं पूर्वरूप आम्, पूर्वरूपसन्धि। प्रियो अपि। इदानीं अपि अधिकम् आसीत्। अपि अग्र अपि अधिकम् आसीत्। पद्मावती भगिनी मा कृपया वदतु, सा वदतु। अपि अधिकम् आसीत्। इकारस्य परे अकार भवति, अतः यत्व यणसन्धि। यणसन्धि नाम न विस्मृतवती। आसीत् अधिकम् अंगुली तकारस्य दकार भवति। आसीत्। का सन्धि अत्र? जस्त्व संधि। उत्तमं। जस्त्व संधि। अंगुली अधिकम् इव। दीर्घ संधि।
ई अधिकम सवर्ण ई दीर्घ संधि। सवर्ण दीर्घ संधि, अरे भगवान, दीर्घ इदानीम् इव संधि अधिकम् उरगक्षता। उरकक्षा इव अधिकम् उरगक्षता। ओकार, अरे ओकार भवति गुणसंधि। गुणसन्धि। इव अधिकम् उरगक्षता। हाँ, अकार उकारयोः मेलनेन गुणसन्धिः भवति। सर्वे अवगन्तुं शक्नुवन्ति वा सन्धिविषये? आं महोदय। कश्चिदपि सन्देहः अस्ति चेत् पृच्छन्तु। अस्तु अस्तु, पश्यन्तु सन्धिः। उषा भगिनी कृपया पठतु। आम भ्राता, नमो नमः। नमो नमः। द्वेषयः अधिकम् अपि विसर्गस्य उत्वं गुणादेशः पूर्वरूपसन्धिः। शिष्टः अधिकं तस्य विसर्गस्य सकारादेशः। तस्य अधिकम् आर्तस्य सवर्ण दीर्घसन्धिः। यथा अधिकम् औषधं वृद्धि संधिः। त्याज्यः अधिकं दुष्टः विसर्गस्य उत्वं गुणादेशः। प्रियः अधिकम् अपि विसर्गस्य उत्वं गुणादेशः पूर्वरूप संधिः। अपि अधिकः आसीत् यन् संधिः। आसीत् अधिकम् अंगुली जश्न संधिः। अंगुली अधिकम इव सवर्ण दीर्घ संधिः। इव अधिकम उर्गक्षता गुण संधिः। उरगक्षता। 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 उरग इत्युक्ते सर्पः। उरगः इत्युक्ते सर्पः। सर्पः। उरुसा गच्छति। उरुसा, which moves through his chest. उरुसा गच्छति उरगः। अस्मिन् श्लोक उरगक्षता। क्षता सर्पेण दृष्टा। दष्टा। इदानीम् अस्मिन् श्लोके कविः किं वदति? द्वेष्योऽपि सम्मतः शिष्टः। क्षमता महोदय, वदतु। क्षता इत्यर्थे दष्टा। दष्टा सर्पदष्टा भवति। बिटन बाय स्नेक। धन्यवादः। द्वेष्योऽपि सम्मतः शिष्टः तस्य आर्तस्य यथौषधम्। आर्तस्य इत्युक्ते रुग्णस्य। यथा रुग्णस्य औषधं तिक्तः सत्यापि सम्मतः इत्युक्ते एक्सेप्टेबल अस्ति। तादृशमेव यथा कोऽपि शत्रुः शिष्टः अस्ति तदपि तस्य दिलीपस्य सम्मतः आसीत्। जैसे कोई भी रोगी होता है, कोई इसको कैसा भी यदि कड़वा औषध हो तो उसको अपने स्वास्थ्य के लिए खाना जरूरी होता है। वो उसको एक्सेप्टेबल है कि मैं उसको खाऊंगा तो मैं ठीक हो जाऊंगा। वैसे ही दिलीप को क्या था, जो लोग जो थे, जो शत्रु अप्रिय लोग थे, जो उसके दोस्त नहीं थे, मित्र नहीं थे, लेकिन वो अच्छे लोग थे, तो द्वेष्योपि सम्मतः। सम्मतः इज एक्सेप्टेबल। शिष्टः सज्जन पुरुष थे, वो अप्रिय होने भी कारण भी वो एक्सेप्टेबल उनके लिए था, क्योंकि उसका स्वभाव क्या था, किसी के ऊपर में राग द्वेष नहीं है, सबके ऊपर में समत्वम है। ये मेरा है, ये मेरा प्रिय है, यदि वो दुष्टता भी करेगा तो मैं उसको सहन करूंगा, वो नहीं। ये मेरा शत्रु है लेकिन बहुत अच्छा है तो उसकी भी मैं घृणा करूंगा, वो भी नहीं। जो सबके लिए अच्छा काम करता है वो मेरा मित्र है, और जो सबके लिए खराब काम सोचता है या करता है वो मेरा शत्रु है। वो दिलीप के मन में ये भाव थे। अस्तु तर्हि दिलीपस्य मनस्थितिः कथम् आसीत्? द्वेष्योऽपि
सम्मतः शिष्टः तस्यार्थस्य यथौषधम यथा आर्तस्य औषधं सम्मतः आसीत् तादृशमेव द्वेष्यो अपि शिष्टः सति सम्मतः आसीत्. So it was acceptable to him, even if the person, although he is a gentleman, but he was not in the friendly relation with Dilipa. But on the other hand, Tyajyo Dushtah Priyopyasid Anguli Uragakshata. Uragakshata Anguli Iva Tyajyah Bhavati. अस्माकं यदा उंगली सर्पदष्टा भवति ते अस्माभिः ताम् उंगलीं छेतव्यं भवति खलु. हम लोग को यदि कोई भी यहाँ पर ये गैंग्रीन होता है या कुछ भी होता है तो यदि डॉक्टर हम लोग को सलाह देता है कि भाई ये अंगुली या ये चीज आपको गैंग्रीन हो गया है या फिर उसमें विष बैठ गया है तो उसको आपको ये कटाना जरूरी है, नहीं तो पूरे शरीर में आपका विष फैल जाएगा और आप मर जाओगे. तो हम क्या करते हैं, अंगुली या कोई भी हमारे शरीर का जो अंग है हम लोग को प्रिय तो है, लेकिन यदि उसमें कोई विष बैठ गया है या अच्छा कोई ऐसे दुष्टता आ गई है, कोई विकार आ गया है, तो हम लोग उसको छोड़ने के लिए मजबूर हो जाते हैं, उसको हम लोग को त्यागना जरूरी हो जाता है. इसी के लिए दिलीप के लिए भी वही था, जो अपना प्रिय है लेकिन वो दुष्ट है तो भी उसे जैसे उर्गक्षता अंगुली इव त्याज्य आसी, जैसे उंगली में सर्पदंश हो जाता है तो उसको हम लोग को काटना पड़ता है, वो हिसाब से यदि हमारा कोई शत्रु, हमारा कोई मित्र है या हमारा परिवार का कोई जन है, लोग है, तो वो भी यदि दुष्टता करता है तो उसे भी त्यागना उसके लिए इतना ही जरूरी था, जैसा हम लोग उंगली को काट करके अलग कर देते हैं. शायद सगर महाराज के 60,001 पुत्र थे, शायद आप जानते हैं. उसमें एक असमंजस करके वो उसका लड़का था, वो बहुत ही दुष्ट था. राजा ने उसको देश निकाल दिया था कि अपने राज्य से तुम चले जाओ. उसका अपना खुद का पुत्र था, फिर भी उसने देश निकाला उसको दिया था, क्योंकि वो सबको, प्रजा को बहुत ही परेशान करता था. छोटे बच्चों को लेकर के पानी में डाल देता था, मार देता था. ये उसको ऐसी वृत्ति हो गई थी उसकी. तो उसके लिए ये सिर्फ दिलीप की बात नहीं है, ये सब रघु राजाओं में ये सब गुण थे. त्याज्यो दुष्ट प्रिय प्यासी अंगुली और गक्षता. जैसे अंगुली में या कोई भी शरीर के अंग में कोई भी विकार हो जाने से हम लोग उसे त्यागते हैं, वैसे ही हम लोग कोई भी प्रियजन यदि कोई दुष्टता आचरता है, कोई भी दुष्ट काम करता है, विकार आ जाता है, तो वो दिलीप उसे छोड़ने में एक पल का भी देर नहीं लगाता था. सब समझ गए श्लोक का अर्थ या कुछ इंग्लिश में बताना है मुझे? अवगन्तुं शक्नुवन्ति खलु? आङ्ग्लभाषायां वक्तव्यं मया? अस्तु, तर्हि वयं सामान्यार्थः मया पूर्वमेव उक्तं, यथा रोगेण पीडितस्य कृते तिक्तम् औषधम् अपि प्रियं भवति, तथा एव दिलीपस्य कृते शिष्टः पुरुषः शत्रु अपि प्रियः अपि आसीत्. दुष्टः प्रिय चेदपि तं सः त्यजति. यथा सर्पेण दष्टा उंगलीं वयं तस्य छेदनं कुर्मः, तादृशमेव राजा दिलीपः तस्य बान्धवानाम् अपि छेदनं करोति यदा ते दुष्टाः भवन्ति या दौष्ट्यम् आचरन्ति इति अर्थः. आङ्ग्लभाषायां भवानी भगिनी कृपया पठतु आङ्ग्लभाषायां. नमो नमः, स्वागतम्. नमस्ते. स्वागतम्. विलम्बेन आगतवती, क्षम्यताम्. आङ्ग्लभाषायां पठतु कृपया. पठामि. इंग्लिश मीनिंग. King Dilipa, being impartial, treated everyone according to their merits.
whether friend or a foe. A good man, though unfriendly, was acceptable to him, just as though distasteful. Medicine is to the sick, and even a friend, if wicked, was to be discarded like a finger bitten by a snake. अस्तु, अवगन्तुं शक्नुवन्ति सर्वे? आम्। अस्तु, देवकी भगिनी कृपया वीडियो उद्घाटयतु। अन्ये ये कोऽपि शक्नुवन्ति चेत् वीडियो उद्घाट्य अहं तं ताम् आह्वयितुम् इच्छामि। पद्मावती भगिनी आम् महोदय। कृपया पठतु, भावार्थं पठतु। भावार्थः। आम्। यथा कश्चन बुद्धिमान् देहस्य हिताय अप्रियम् औषधं सेवते, किन्तु यदि तस्य अङ्गुली सर्पेण दष्टा तर्हि निजाङ्गुल्याः छेदनमपि छेदनाय अपि सज्जः भवति। सज्जः भवति। सज्जः मीनिंग he was ready to रेडी सज्जः सज्जः परीक्षायाः कृते वयं सज्जः भवामः। यस् रेडी दुर्जनः चेदपि अयं मम बन्धुः, अतः तस्मिन् स्निह्यामि स्नेहितः वा सर? स्नेहं करोमि। स्नेह्यामि। सुजनः चेदपि सः शत्रुः, अतः तस्मै द्वेष्मि इति राज्ञः मतिः न। तस्य शिष्टः एव बन्धुः, दुष्टः एव शत्रुः इत्यर्थः। भवती अवगन्तुं शक्नुवन्ति वा? यस् सर्। अस्तु, इदानीं शोभा भगिनी अग्रे पठतु कृपया। यथा बुद्धिमान् देहस्य हिताय अप्रियम् औषधं सेवते, किन्तु प्रियां निजाङ्गुलिम् अपि छिनत्ति यदि सा सर्पदष्टा भवति। अवगन्तुं शक्नुवन्ति वा? आम्। अस्मिन् श्लोकस्य अर्थे कोऽपि सन्देहः अस्ति चेत् पृष्टव्यः। ऐसे कि जैसे उसके लिए जो दुष्ट होने पर भी जो लोग दुष्ट होते हैं थे उसके लिए वो शत्रु थे, और जो सज्जन व्यक्ति थे वो उसके मित्र थे। उसके और कोई दूसरा नहीं था कि ये मेरा है तो मुझे, यदि वो दुष्ट है तो भी मैं उसका अवगमन करूं या उसका जो भी दोष है उसको मैं छिपाने का कोशिश करूं, वैसा नहीं था। जो सबके लिए अच्छा है वो मेरे लिए भी अच्छा है, जो सबके लिए खराब है तो मेरे लिए भी वो खराब। सिंपल। और जो दुष्ट थे उसको जैसे कि सर्पदंश होने के बाद उनको छेदन करते, वैसे उसको भी त्याग देता। हाँ, जो प्रिय व्यक्ति है, यदि हम लोग की अंगुली या कोई भी शरीर का कोई भी अंग यदि विषयुक्त हो जाता है या उसको गैंग्रीन हो जाता है तो हम उसको काट करके अलग करते हैं। यदि वो नहीं करेंगे तो या फिर पूरा हाथ में या फिर पूरा बॉडी में हम लोग को विष फैल जाएगा और अल्टीमेटली हम लोग मर जाएंगे। तो वो वही करता था, जहां पर जरूरी है छोटा काटने से यदि अलग हो जाता है और समाज का कल्याण होता है तो वो काट करके भी वो उसको अलग कर देता था। अपना कोई भी प्रिय होते हुए भी उसको अलग कर सकता था वो। अस्तु। तर्हि वाक्यविश्लेषणं तथा विभक्तिः। अस्मिन् श्लोके वाक्यविश्लेषणं विभक्तिः कथं पठामः? अस्मिन् श्लोके प्रथमम् आदौ तु तिङन्तं पदम् अथवा क्रियापदं किं,
इति अस्माभिः द्रष्टव्यम्। अनन्तरं विभक्ति अनुसारेण पदानां विवरणं वयं कुर्मः। अस्तु, पश्यतु अत्र प्रयासं कुर्वन्तु। अहं वदामि। हाँ, वदतु। आदौ यदि शक्यते चेत् वीडियो उद्घाटयतु। आं महोदय। आसीत्, क्रियापदम् आसीत्, सम्यक् वा? आम्। प्रथमा विभक्ति द्वेष्यः, सम्मतः, शिष्टः, औषधं, त्याज्यः, दुष्टः, प्रियः, अंगुली, उरगक्षता। उरगक्षता अंगुली. So uragakshata is a visheshana to anguli. So anguli being in the prathama vibhakti, uragakshata will be also in the prathama vibhakti. आम्। इदानीं अपि अव्ययम्, तस्य षष्ठी एकवचनम्, आर्तस्य षष्ठी एकवचनम्, यथा अव्ययम्, दुष्टः, अपि अव्ययम्, इव अव्ययम्। अस्तु, पश्यन्तु। क्रियापदम् आसीत्, आसीत्, विभक्तिः प्रथमा विभक्तौ द्वेष्यः, सम्मतः, शिष्टः, त्याज्यः, दुष्टः, प्रियः, अंगुली, उरगक्षता। एतानि पदानि प्रथमा विभक्तौ सन्ति। द्वितीया औषधम्, षष्ठी तस्य आर्तस्य, अव्ययम् अपि यथा इव अपि। इदानीं वयम् अन्वयार्थः पश्यामः। शिष्टः सज्जनपुरुषः, द्वेष्य अपि शत्रु अपि अथवा अप्रियजनः, आर्तस्य रुग्णस्य रोगिणः, औषधं भेषजं मेडिसिन तस्य राज्ञः दिलीपस्य, सम्मतः अनुमतः आसीत् एक्सेप्टेबल टू हिम, दुष्टः दुर्जनः, प्रियः चेदपि प्रेमास्पदी भूतो अपि मित्रबंधु, उरगक्षता सर्पदष्टा बिटन बाय स्नेक और सर्पेण दष्टा तृतीया तत्पुरुष समासः। अंगुली इव, अंगुली इत्यस्य अपर अर्थः अस्ति करशाखा अथवा हस्तशाखा। अंगुली इव, करशाखा इव, त्याज्य परिहार्यः आसीत्, त्यक्तुं योग्यः त्याज्यः, यत् प्रत्ययः। इदानीं वयम् अन्वयं प्रति गच्छामः। आसीत् इति वयं क्रियापदं स्वीकृतम् अस्माभिः। अत्र द्विवारम् अस्माभिः स्वीकर्तव्यं भवति। आदौ प्रथमं किं कुर्मः, तस्य यथा पादस्य वयं तस्य खण्डान् वयं कुर्मः। यथा आर्तस्य औषधं सम्मतः आसीत्, यथा, so he gives an example first, यथा आर्तस्य औषधं सम्यक् आसीत्, तथा तादृशमेव। इदानीं पश्यतु, तथा शिष्टः द्वेष्यः अपि तस्य सम्मतः आसीत्। So yatha tatha, first he give the example and then he give the original. So yatha rugnasya artasya औषधं सम्मतः आसीत्, तथा शिष्टः द्वेष्यो अपि तस्य सम्मतः आसीत् इति अर्थः। So first stanza इति अन्वयः समाप्तम्। इदानीं द्वितीयं
पंक्तौ किम् अस्ति? आसीत् इति क्रियापदम्, नरः इति वयम् अध्याहर्तव्यम् अस्माभिः। तुष्टः नरः प्रियः अपि उर्गक्षता अंगुली इव त्याज्यः आसीत्। दुष्टः नरः, नरः अस्माभिः अध्याहर्तव्यम् फॉर अवर अंडरस्टैंडिंग। दुष्टः कः? दुष्टः नरः, पुरुषः, यत् कोऽपि जनः। दुष्टः नरः प्रियः अपि, in spite of him being a loved one, so he is to be discarded like a uragakshata anguli iva. Uragakshata sarpena drashta anguli iva त्याज्यः आसीत् दिलीपस्य कृते। अस्तु, तर्हि पुनः पश्यामः। दुष्टः नरः प्रियः अपि उर्गक्षता अंगुली इव त्याज्यः आसीत्। उरगक्षता इत्युक्ते? उर्गक्षता सर्पेण दष्टा, बिटन बाय स्नेक। ओ हाँ। उरग, उरसा गच्छति, सः उरगः। Urasa by chest, moving by the chest. He doesn't have the feet, so uraga. अन्वयः कथं भवति? शिष्टः द्वेष्यः चेदपि आर्तस्य औषधं यथा तस्य सम्मतः आसीत्। दुष्टः प्रियः चेदपि उर्गक्षाता अंगुली इव तस्य त्याज्यः आसीत्। अस्मिन् सन्देहः अस्ति वा? भवानी भगिनी वदतु। एकम् उदाहरणं वक्तुम् इच्छामि। वदतु। विवक्ष्यामि। साधु वा? साधु। हिरण्यकशिपु प्रहलादौ तथा समानमस्ति किल? हिरण्यकशिपु स्वस्य पुत्रस्य हननं कर्तुम् इष्टवान् किल? स्वस्य पुत्रः चेदपि, परन्तु तस्य पुत्रः तु शिष्टः आसीत्, न तु दुष्टः। दुष्टः न आसीत्, परन्तु in his what is it? In his sight is against him, no? He was against him, no? According to him, he was dushta. He was telling, I am the God, I am the only God. So everyone should praise me and pray to me. But Prahlada did the other way, no? He prayed to Narayana. That is why he wanted to kill his own son. उत्तमम्। समानमेव किल? साधु वा? आम्, वक्तुं शक्नुमः। धन्यवादः। अन्य कोऽपि प्रश्नः अस्ति वा? अस्तु, तर्हि व्याकरणंशः समासः वयं पश्यामः। द्वेष्यः, द्वेष्टुं योग्यः, so deserving to be hated। अकारान्त पुल्लिंग प्रथमा एकवचन द्वेष्यः, द्वेष्टुं योग्यः, द्विष् धातु यत् प्रत्ययः। त्याज्यः, त्यक्तुं योग्यः, which can be given up। अकारान्त पुल्लिंग प्रथमा एकवचन। उरगक्षता, उरगेण क्षता तृतीया तत्पुरुष समास। आकारान्त स्त्रीलिंग प्रथमा एकवचन। उरगक्षता अंगुली। उरग इत्यस्य कथं व्युत्पत्ति कथम अभवत्? उरसा गच्छति इति उरगः। Who is moving through his chest, by his chest, so accordingly uragakshata, uragah। सम्मतः, सम उपसर्गेण सह मन धातु कृत प्रत्ययः। पुल्लिंग प्रथमा एकवचन। सम उपसर्ग मन धातु कृत प्रत्ययः। पुल्लिंग प्रथमा एकवचन। टू अप्रूव, सम्मतः टू अप्रूव। शिष्टः,
अकारांत पुल्लिंग प्रथमा एकवचन शिष् धातु अधिकं कृत प्रत्ययः शिष्टः इत्युक्ते माननीयः, which is acceptable or which is साधु पुरुषः। तस्य दकारांत तत् शब्दः पुल्लिंग अथवा नपुंसकलिंग तस्मिन् श्लोके पुल्लिंगः षष्ठी एकवचनम्। आर्तस्य आंग इति उपसर्गेण सह रु धातुक्त प्रत्ययः, आंग उपसर्ग रु धातुक्त प्रत्ययः अकारांत पुल्लिंग षष्ठी एकवचनम्। कष्ट प्राप्तस्य रुग्णस्य इति अर्थः। यथा अपि इव अव्ययम् औषधम् अकारांत नपुंसकलिंग द्वितीया एकवचनम्। दुष्टः अकारांत पुल्लिंग प्रथमा एकवचनम्। दुष्यति इति दुष्टः अधमः। यः जनः किमपि दुष्यति सः दुष्टः अधमः। प्रियः अकारांत पुल्लिंग प्रथमा एकवचनम्। भवान् दुष्यति वदतु। इति अधमः? न अपरः अर्थः अधमः, दुष्टः अथवा अधमः। अपरः अर्थः। अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम्। अभीष्ट प्रिय इज अभीष्ट। हृदय इज अदर मीनिंग इज हृदय। प्री तर्पणे इति धातोः क प्रत्ययः। प्री तर्पणे धातोः कः प्रत्ययः। आसीत् अस् भुवि धातु लंग लकार प्रथम पुरुष एकवचनम्। अंगुली ईकारांत स्त्रीलिंग प्रथमा एकवचनम्। करशाखा इति अर्थः। अस्मिन् श्लोके उपमालंकार वर्तते। अंगुली इति उपमानम्। दुष्टः जन उपमेयः। इव इति उपमावाचक शब्दः। त्याज्यत्वं साधारण धर्मः। पूर्णोपमा इति। तर्हि अस्मिन् श्लोके कोऽपि सन्देहः अस्ति चेत् पृष्टव्यः। अस्ति वा सन्देहः? प्रश्नः अस्ति? औषधं प्रथमा उत द्वितीया? द्वितीया। अत्र कर्मपदम् अस्ति। अत्र पश्यतु, औषधं कर्मपदम् अस्ति। आर्तस्य औषधं सम्मतः आसीत् इति। अस्तु, अहं तु प्रथमा उक्तवती। मया सम्यक् रीत्या न श्रुतम्। धन्यवादः। अस्तु, तर्हि 29तमः श्लोकं प्रति गच्छामः। अत्र कविः उत्प्रेक्ष्यते। So he is doing something utpreksha something very out of the ordinary. Tam vedha vidadhe nunam mahabhuta samadhina tatha hi sarve tasyasan pararthaika phalagunaha. Tam vedha vidadhe nunam महाभूत समाधिना तथा हि सर्वे तस्यासन् परार्थैक फलागुणाः। कोऽपि अनुवक्तुम् इच्छति वा? भवानी भगिनी वदतु। तं वेधा विदधे नूनं द्विवारं विदधे नूनम् एकवारं पुनः। समाधिना तथा हि सर्वे तस्यासन् परार्थैकफलागुणाः। उत्तमं। पदच्छेदं करणीयं वा? अनन्तरम् एकवारम् अन्य कोऽपि अपि वदेत्। कोऽपि वक्तुम् इच्छति वा? सर्वे वीडियो। अहं वदामि। आशुतोष महोदय, भवान् वदतु। तं वेधा विदधे नूनं महाभूत समाधिना तथा हि सर्वे तस्यासन् परार्थैकफलागुणाः। परार्थैकफलागुणाः। परार्थैकफलागुणाः।
सो परार्थ एकफलाः गुणाः इति अर्थः। इदानीं पदच्छेदः फ नास्ति, फ अस्ति किल? परार्थ एकफलाः गुणाः। फला भवान् फल महाप्राणं भवति। फ कफला नास्ति। फला गुणाः अत्र फ इति तु लिखितमस्ति भगिनि। पर उच्चारणं फ भवति। परार्थैकफला गुणाः। हिंदी ये लोग हिंदी जानते हैं, उनको तो फ ही आता है ना। मैं नहीं समझा क्या पूछना चाहती हैं आप। नहीं, वो कह रहे हैं मेरा उच्चारण में दोष है क्या? बोलते हैं। मैं समझ गया हूँ, मैं हिंदी भाषी हूँ, इसलिए मुझे कभी कभी वो एक गड़बड़ हो जाती है। ये आप ठीक कह रही हैं, इसको फल होना चाहिए, फ नहीं। वो जो इसमें क्या होता है, जो हिंदी भाषी है या जो इंग्लिश भी बोलते हैं, तो सामान्य रूप से हम लोग फ बोलते हैं। फ ऐसे संस्कृत में फ पूरा उच्चार होना चाहिए ओष्ठ से, लेकिन हिंदी और इंग्लिश में हम लोग फ बोलते हैं, हाफ फ। सो फ्लावर जैसे बोलते हैं हम लोग, फ्लावर नहीं बोलते हैं, फ्लावर। सो लेकिन संस्कृत में फलम पूरा बोलना है, फ फलम, फलम नहीं, फलम। सो तथा हि सर्वे तस्यासन् परार्थैक फला गुणाः। फला गुणाः, फला गुणाः नहीं, फला गुणाः। अस्तु, पदच्छेदः कः करोति? कानाहुयामि, कानाहुयामि। सुंदरेश महोदय, भवान् करोति वा? अस्तु, यः कर्तुम् इच्छति चेत् वदतु, अन्म्यूट् भूत्वा वदतु। शोभा भगिनी वक्तुम् इच्छति वा? करोतु। तं वेधा विदधे नूनं महाभूत समाधिना, एक ही शब्द, समस्तपदमस्ति। तथा हि सर्वे तस्यासन् परार्थे। पुनः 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 एकवारं पश्यतु ध्यानेन। तस्य आसन्, तस्य आसन् परार्थे एकफला गुणाः। परार्थैकफलाः इति समस्तपदं, परार्थैकफलाः गुणाः। उत्तमम्। इदानीं सन्धेः विषये वक्तुम् इच्छति वा? अत्र पश्यतु, पर अर्थ एकफलाः, परार्थैकफलाः, पर अर्थ एकफलाः, परेषाम् अर्थे एव तस्य फलं भवति। तस्य सर्वे गुणाः परेषाम् उपकाराय एव भवन्ति इति अर्थः। दिलीपस्य विषये वयं वदामः। वदतु सन्धेः विषये। तं वेधाः विदधे, विसर्गसन्धिः। वेदाः विदधे, तर्हि वेदाः अत्र विसर्गस्य लोपः भवति। वक्तुं शक्यते न, पुनः किं न श्रुतं महोदय, भगिनी वदतु। वेदाः विदते दे विसर्गस्य लोपः प्रकृतिभावसन्धि। न न न, हसि च सूत्रेण भवति। अत्र हर्षवर्णः भवति खलु, तत्र मृदुव्यञ्जनम् अपि वक्तुं शक्नुमः। हसि च सूत्रेण तस्य विसर्गस्य लोपः भवति। न न, हसि च न, मम दोषः। आकारान्त, यदा आकारपर यदि विसर्ग भवति, तर्हि स्वरे परे अथवा मृदुव्यञ्जने परे तस्य लोपः भवति।
स्वरे परे अथवा मृदुव्यञ्जने इदानीम् अवगतम्। भेदाः विदधे। विदधे। नूनं महाभूत समाधिना अनुस्वार संधि। तस्य आसन् सवर्ण दीर्घ संधि। पर अर्थ परार्थ सवर्ण दीर्घ संधि। परार्थ अधिकम् एक परार्थैक फलाः एक एव पदमस्ति अत्र पदे पदमध्ये परार्थ एक फलाः परार्थैक फलाः वृद्धि सन्ति। अत्र परार्थैक फलाः अधिकं गुणाः अनयोः मध्ये विसर्गलोपः। अस्तु अत्र अर्थैक अत्र मयापि विसर्गलोपः न लिखितम् अनन्तरं लिखिष्यामि। इदानीं किं वक्तुम् इच्छति यदा वयं किमपि बहु उत्तमं पश्यामः तर्हि वयं किं वदामः साक्षात् ब्रह्मा एव तं सृजितवान् इति। कोई भी चीज बहुत अच्छी होती है। हाँ बोलिए। एक डाउट है, ये आपने लिखा भी परार्थे कफलाः अधिकम गुणाः और लिखा विसर्गस्य लोपः, तो हाँ, इसमें लोप तो आकारांत नहीं के हुआ। फलाहा जो है वो गुणाहा जो है उसका विशेषण है, तो फलाहा में भी विसर्ग होगा फलाहा। अच्छा, और जैसे हम लोग बोले थे आकार के बाद में यदि विसर्ग होगा उसके बाद मृदु व्यंजन होता है तो विसर्ग का लोप होता है। जैसे हम लोग यहाँ पर भी आगे में जैसे बोला भगिनी ने, तो जी, जी। आकार के बाद विसर्ग होने के बाद यदि स्वर और या मृदु व्यंजन होगा तो उसका लोप होगा विसर्ग का। इसलिए हम लोग फला के बाद में विसर्ग नहीं लिखे हैं यहाँ। जी धन्यवाद। कोई भी चीज बहुत अच्छी होती है या कोई भी बहुत सुंदर होती है तो हम लोग क्या कहते हैं कि साक्षात ब्रह्मा ने इसका सर्जन किया है, राइट। तो यहाँ भी कवि वही बोलना चाहते हैं, तम इत्युक्ते दिलीपम वेधा, वेधा इत्युक्ते सृष्टिकर्ता ब्रह्मा, वेधस इति सकारांत पुल्लिंग शब्द, सकारांत वेधस शब्दः, वेदाः वेदसो वेदसः इति प्रथमा विभक्तो भवति। तर्हि वेदाः विदधे इत्युक्ते सर्जितवान् सृष्टवान्, नूनं निश्चयेन महाभूत समाधिना। अस्माकं वयं भवन्तः सर्वे जानीयुः पञ्चमहाभूतानि सन्ति खलु, पृथिवी आकाश तेजो वायुः अग्निः। साक्षात् वयं सर्वे पञ्चमहाभूत समाधिना एव सृष्टवन्तः, परन्तु अयं दिलीपः साक्षात् ब्रह्मणः एव सर्जितवान्। सो सभी के जो महाभूत समाधि है, महाभूत है, सभी के ऊपर में हमेशा परोपकार के गुण ही होते हैं। पृथ्वी का जो गुण है हमेशा क्षमा करती है, सबको देती है, धन धान्य सबको देती है, अपने लिए कुछ भी नहीं रखती। जैसे जल है, वो अपने लिए कुछ भी नहीं है, सब दूसरों के लिए है। वायु अपने लिए कुछ भी नहीं है, आकाश अग्नि सभी दूसरों के हित के लिए ही उनका जन्म हुआ है, उसको बनाया गया है। सो ब्रह्मा किम किम अकुर्वत यत् महाभूत समाधिना एव दिलीपम सर्जितवान् स्वहस्तौ।
इसीलिए सभी का जो अच्छे गुण हैं, सभी जैसे पंच महाभूत समाधि, तो हम लोग भी पंच महाभूत समाधि से बने हैं, लेकिन हम लोग क्या दिलीप के जैसे हैं क्या? हम लोग क्षमावान हैं क्या? हम लोग किसी के लिए हमेशा अच्छा सोच सकते हैं क्या? नहीं सोच सकते। इसीलिए हम लोग में और दिलीप में ये फर्क बताया गया है। ये उत्प्रेक्षा अलंकार है, बहुत ही अच्छा, जो से उपमेय और उपमान एक ही है, ऐसा बताया गया इसमें। तो महाभूत समाधिना एव ब्रह्मणः दिलीपः सृष्टः इति वक्तुम् इच्छति दिलीप कविः। किमर्थम् इति कविः वदति, तस्या सर्वे गुणाः, तस्याः इत्युक्ते दिलीपस्य सर्वे गुणाः परार्थैकफलाः एव आसन्, परेषाम् उपकाराय एव सर्वे गुणाः तस्य आसन् इति अर्थः। सो तम वेधा, तम इत्युक्ते दिलीपम, वेधा इत्युक्ते ब्रह्म सृष्टिकर्ता, विदधे सर्जितवान् सृष्टवान् न्यूनं निश्चयेन महाभूत समाधिना, समाधियन्ते इति समाधि, टू accommodate, to join all the things, to mix all the things. So by mixing panch mahabhutani, Brahma himself created Dileepa. So Dileepa got all the good qualities of the panch mahabhutam. Paresham upakara eva sada karoti sma. So tam vedha vidadhe nunam महाभूत समाधिना तथा ही सर्वे तस्यासन परार्थैक फलाः गुणाः, तस्य सर्वे गुणाः परार्थैक फलाः एव आसन्, परस्य उपकाराय परेषाम् उपकार एव फलं यस्य सः परार्थैक फलाः गुणाः इति। अवगन्तुं शक्नोति वा? पुनः एकवारं वक्ष्यामि। अवगन्तुं शक्नोमि। कोऽपि मनोरमा भगिनी प्रश्नः अस्ति वा? आम्, भवान् उक्तवान् उत्प्रेक्षा इति। What is the difference between utpreksha and atishayokti? So atishayokti, it is basically the same. It is just a way of telling. Here the upman and upameya is one and the same to the highest level possible. So just he says that Brahma himself made this. So generally he don't make, we just assume that directly is made by Brahma, because he got all the qualities of this Panchamahabhuta. So always doing good for others. So he must be made directly by Brahma. So he doesn't have anything of any bad qualities that might be happening to if he has been given birth by a human being. If he is made by a human being, there must be chances that he may get some bad vices or some bad qualities. But because he didn't have any vices or bad qualities, he must be nischena created by Brahma himself by this Panch Mahabhutam. Tattva avagatam. So you're saying it is an extreme form of atishayokti? Yeah. Yes. So he is making upameya and upamana same. He wants to say it is the same thing, like Mahabhuta Samadhi and his guna and Mahabhuta Samadhi, his guna are the same. So he is the same basically. But Kavi, his Kavi Kalpana eva asti. So he wants to the biggest extent possible. Kavi he Kalpana eva nishchayena. Kalidasena upma api advitya bhavati. Bhavantah sarve janiyuhu. धन्यवादः। अत्र पश्यतु, सामान्यार्थः कोऽपि पठति वा? मनोरमा भगिनी पठतु कृपया। सामान्यार्थः ब्रह्मा यथा कारण
सामग्र्या पृथिव्यादि महाभूतपञ्चकं निर्मितवान् तथैव तया एव तयैव कारण तयैव कारणसामग्र्या दिलीपमपि ससर्ज इति अहं कालिदासः उत्प्रेक्षे। अत एव दिलीपस्य सर्वे गुणाः महाभूतानां गुणवत् एव परार्थैकप्रयोजनाः अभूवन्। सृष्टिकर्ता विधाता पञ्चानां महाभूतानां समावेशेन दिलीपं निर्मितवान्। अतः तस्य सर्वे गुणाः परेषाम् उपकारार्थम् एव आसन्। अवगन्तुं शक्नुवन्ति वा? आं महोदय। अन्य कोऽपि संशयः अस्ति अस्मिन् श्लोके? आङ्ग्लभाषायां आशा भगिनी पठतु। नमो नमः। नमो नमः। King Dilipa's virtues were completely dedicated to the benefit and welfare of others, just like the Panch Mahabhutas. Verily, the Creator fashioned him with the ingredients of the 5 elements, for all his qualities had solely the good of others for their object. अस्तु, भावार्थः कोऽपि पठति वा? कापि पठति? शोभा भगिनी पठतु। अहं पठामि। रीटा भगिनी न विद्यते अथ कथम् आह्वयामि? अहं उक्तवान् आसं यत् कृपया सम्भवति चेत् वीडियो उद्घाटयन्तु, तर्हि अहं सर्वान् आह्वयितुं शक्नोमि। अस्तु, इदानीं शोभा भगिनी कृपया पठतु। प्रजापतिः यया कारणसामग्र्या पञ्चभूतानि सृष्टवान्, तथा एव कारणसामग्र्या दिलीपमपि तया एव कारणसामग्र्या दिलीपमपि रचितवान् नूनम्। शब्दस्पर्शादयः कारणगुणाः जगद्विताय एव भवन्ति, तथैव दिलीपस्य औदार्यदयादि गुणाः स्वार्थलेशं विना परार्थाय एव आसन्। ब्रह्मा यान् अंशान् निधाय पञ्चानां महाभूतानां सृष्टिं कृतवान्, तान् एव अंशान् निधाय राजानं दिलीपम् अपि सृष्टवान्। एक निमिषं भगिनी, अत्र कवि किं वक्तुम् इच्छति? जो पंच महाभूत का निर्माण जो ब्रह्मा ने किया है, पृथ्वी आकाश जल तेज वायु, वो पंच महाभूतों का निर्माण, खुद पंच महाभूतों का निर्माण जो सामग्री से हुआ है, उसी सामग्री से दिलीप का निर्माण भी हुआ है। केवल पंच महाभूत से नहीं हुआ, पंच महाभूत सामग्री जिससे बनाई गई है, जैसे आकाश का निर्माण किससे हुआ है, पृथ्वी का निर्माण किससे हुआ है, तो वो जो सामग्री से पृथ्वी बनी, वो जो सामग्री से आकाश वायु अग्नि जो बने, वो ही सामग्री से शायद डायरेक्ट दिलीप का निर्माण हुआ है। इसलिए सभी दिलीप में सभी के अच्छे भाव हैं, केवल अच्छे गुण हैं, किसी का दोष नहीं आया उसमें। ये एक अंश यहाँ पर देखने लायक है। हाँ, पुनः पठतु भगिनी। ब्रह्मा यान् अंशान् निधाय पञ्चानां महाभूतानां सृष्टिं कृतवान्, तान् एव अंशान् निधाय राजानं दिलीपम् अपि सृष्टवान्। यतः पंचमहाभूतानि परोपकारं कुर्वन्ति, ततः राजा अपि परोपकारं करोति स्म। अर्थात् यथा पंचमहाभूतानि परार्थानि एव सन्ति, तथा एव राज्ञः दिलीपस्य अपि गुणाः परार्थाः एव आसन्। इदानीम् अवगन्तुं शक्नुवन्ति कीदृशः उत्प्रेक्षा दिलीप कविना कृता। So not only saying that he is created by the Brahma itself, he is saying the Brahma created him with the samagri by which he created the Pancha Mahabhutani. Not only the Pancha Mahabhutani, but he used that particular element by which he created the Pancha Mahabhutani. So he got the best of the element, right? The root of the element.
So there is no mixture of any dosha in that. So just imagine the kalpana of Kalidasa. That is why it's called Utpreksha Alankara. अन्वयार्थः वयं पश्यामः. विदधे, यदा वयं वदामः विधाता, विदधे इत्युक्ते असृजत्, सृष्टिकर्तवान्, सर्जितवान्, सृष्टवान्. महाभूत समाधिः, पंचमहाभूत कारण सामग्री, जो जिससे पंचमहाभूत बने हैं वो. महाभूत समाधिना पंचमहाभूतानां समावेशेन. समाधि इत्युक्ते टू मिक्स अप द पंचमहाभूतम. समाधीयन्ते अनेन इति महाभूत समाधिना. सो समाधि का अर्थ यहाँ पर मिक्सचर है, टू मिक्स द पंचमहाभूतानि. नूनम इत्युक्ते निश्चयेन वेदाः, ब्रह्मा प्रजापति सृष्टिकर्ता, परार्थैक फलाः, परेषाम् उपकाराय प्रयोजनाय अथवा परोपकारार्थम एव परार्थैक फलाः. तम राजानं दिलीपं हि निष्कारणं तस्य राज्ञा दिलीपस्य सर्वे सकलाः गुणाः इत्युक्ते. गुणाः दया आदयः गुणाः आसन् अवर्तन्त. So these are just equivalent padam, so we can use it in the anvaya or to write a bhavartha. इदानीम् अन्वयं प्रति गच्छामः. प्रथमं चित्रं विदधे इति क्रियापदम् अस्माभिः अत्र दृष्टः. तं वेधा विदधेनूनं पंचभूत समाधिना. सो प्रथमं क्रियापदं विदधे. कः विदधे? वेदाः विदधे. सो who created? So वेदाः इत्युक्ते ब्रह्मा created. कं विदधे? तं इत्युक्ते दिलीपं विदधे. केन विदधे? महाभूत समाधिना विदधे. Veda means वेदाः ब्रह्मा, ब्रह्मा सृष्टिकर्ता, विधाता. सो बहुवचनं किमर्थं? पुनः पश्यतु भगिनि. वेदाः बहुवचनम् अस्ति किल? न, बहुवचनं नास्ति. वेदस् इति सकारान्त पुल्लिङ्ग शब्दः. वेदाः, वेदसौ, वेदसः इति रूपं भवति. वेदाः इत्युक्ते प्रथमा विभक्तौ. यथा अंगिरस् इति शब्दः अस्ति. अंगिरा, अंगिरसौ, अंगिरसः, अंगिराः इति प्रथमा विभक्तौ. चन्द्रमाः, चन्द्रमस् इति प्रातिपदिकं. चन्द्रमाः, चन्द्रमसौ, चन्द्रमसः इति रूपाणि भवन्ति. आकारान्त एव. सकारान्त पुल्लिङ्ग सकारान्त, परन्तु प्रथमा विभक्तौ विसर्ग भवति. यथा बहुवचने राम शब्दे यदा अकारान्त पुल्लिङ्ग शब्दे बहुवचनं रामाः भवति, तादृशमेव रूपं भवति, परन्तु इति प्रथमा विभक्तौ एव एकवचनं भवति. वेदाः. धन्यवादः. वेदस् इति सकारान्त पुल्लिङ्ग शब्दः. अस्तु. वेदाः जातम्. इदानीं द्वितीयं वाक्यं पश्यामः. अस्मिन् पङ्क्तौ आसन् इति क्रियापदम् अस्ति. आसन्. अस्तु. के आसन्? गुणाः आसन्. कीदृशाः गुणाः? परार्थैकफलाः गुणाः आसन्. कस्य गुणाः आसन्? तस्य दिलीपस्य गुणाः आसन्. पुनः कीदृशः गुणाः? सर्वे गुणाः दिलीपस्य परार्थैकफलाः एव आसन् इति. इदानीम् अन्वयं कुर्मः. अत्र द्वितीयं चित्रे अपि पश्यन्तु. आसन् इति क्रियापदं स्वीकृतं. तथा हि तस्य गुणाः, तस्य सर्वे गुणाः परार्थैकफलाः आसन् इति रूपं सामान्यवाक्यम्.
के गुणाः के कीदृशाः परार्थैकफलाः पुनः कीदृशाः सर्वे कस्य तस्य दिलीपस्य। अन्वयः संपूर्णं कथं भवति? भेदाः तं तम् इत्युक्ते दिलीपं महाभूतसमाधिना विदधे नूनं निश्चयेन सृष्टवान्, तथा हि तस्य सर्वे गुणाः परार्थैकफलाः आसन्। भेदाः दिलीपम् अत्र तं महाभूतसमाधिना विदधे नूनं, तथा हि तस्य सर्वे गुणाः परार्थैकफलाः आसन्। So Brahma definitely created him, Dilipam, through the Pancha Mahabhuta Samadhina. So the basic elements of the Pancha Mahabhuta, not just Pancha Mahabhutani, but the basic good elements of the Pancha Mahabhutani, because Dilipa, all these virtues were for others only, not for himself. He was taking the taxes just for, not for himself, but for the praja only. For prajaya prajabhyah eva karam svikaroti. Saha vivaham created, sasarja. So, saha parinitavan vivaham akarot. Kimartham karot? Kamayana. Parantu santanaya eva karot. Tasya dharmaha asit. Yato sa raja asti. तस्य राजा राजवंशः अपि अग्रे भवेत्, अतेन सः विवाहम् अपि अकरोत्। तस्य सर्वे गुणाः एव देवात्मकगुणाः इव विद्यते इति कविना उक्तम्। अत्र व्याकरणंशाः तासमासः। नूनम् इत्युक्ते निश्चयेन इति अव्ययम्। भेदाः सकारान्तः भेदशब्दः पुल्लिंग प्रथमा एकवचनम वेदस। महाभूत समाधिना समाधीयते अनेन इति समाधिः। समाधीयते बाय मिक्सचर सम उपसर्गेण सह अनन्तरम आंग इति उपसर्गम धा धातु कि प्रत्ययः। So if you want to write, just can write it down. We will come the krudanta portion after we finish the Raghuvamsha. We'll take the Krudanta class separately. Samadhiya anena iti samadhi. Sama upsarga, ang upsarga, dha dhatu ki pratyayah. Samadhi. So Mahabhuta. Mahatbhutam Visheshana Purvapad Karma Dharaya Samasa. Bhutam Tasya Visheshanam Mahat. So Visheshana Purvapad Karma Dharaya Samasa. Mahabhutanam Samadhihi. तेन षष्ठी तत्पुरुष समासः। ये समासान् पठितवन्तः ते ज्ञातुं शक्नुवन्ति। महाभूतं महद्भूतं भूतम् इत्युक्ते पदमस्ति, तस्य विशेषणमस्ति महत्। विशेषण पूर्वपद कर्मधारय समासः। महाभूतानां समाधिः षष्ठी तत्पुरुष समासः तेन। सो महाभूत समाधिना इति समस्तपदं भवति। इकारान्तः पुल्लिंग तृतीया एकवचनं महाभूत समाधि इति शब्दः। कानि महाभूतानि इति पृथ्वी जलम् आकाशः तेजस अथवा अग्निः वायु एतानि पंच महाभूतानि सन्ति। तम् इत्युक्ते दकारान्त तद् शब्दः द्वितीया विभक्ति पुल्लिंग एकवचनं। विदधे फी उपसर्गेण सह धा विधाय धारण पोषणयोः इति धातुः कर्तरि लिट् लकार प्रथम पुरुषः आत्मनेपदिनः एकवचनम्। विदधे नम तथा ही अव्ययम् तस्य दकारान्त तत् शब्द षष्ठी एकवचनं पुल्लिंगम्। सर्वे अकारान्त सर्व शब्दः पुल्लिंग प्रथमा बहुवचनम्। गुणाः अकारान्त पुल्लिंग प्रथमा बहुवचनम्। परार्थैक फलाः परेषाम् अर्थः परार्थः। सो षष्ठी बहुवचनम् षष्ठी तत्पुरुष समास। परार्थ एकं फलं येषां ते बहुव्रीहि समास। परार्थः एकं फलं येषां ते। सो only
परार्थ एव तस्य फलमेव आसीत्. So he was not doing anything for himself. All he was doing for others' benefit. So he was parartheka phalaha. So gunaha अस्य गुणाः अस्त्यस्य विशेषणमस्ति परार्थैक फलाः. अस्तु तर्हि श्लोकद्वयम् अस्माभिः समाप्तम्. अस्माकं समयः अपि समाप्तं भवति. अग्रिमे कक्षातः अहं चिन्तयामि श्लोकत्रयं यदा वयं स्वीकर्तुं शक्नुमः किञ्चित् त्वरया गच्छामः. यदा किञ्चित् समयः अधिकं भवति चेत् क्षन्तव्यः, यतोहि बहूनां श्लोकानाम् अध्ययनम् इतोपि अस्ति अस्माभिः कर्तव्यं भवति. तर्हि निश्चयेन अग्रिमे सप्ताहे वयं मेलिष्यामः. अहं प्रयतिष्ये यदा सप्ताहे द्विवारं यदि कर्तुं शक्नोमि चेत् रात्रौ अपि एकः वर्गः अस्माभिः कर्तव्यः भवति, यतोहि बहूनां श्लोकानाम् अध्ययनम् अपि अवशिष्टः अस्ति चेत्. अस्तु तर्हि अद्यतनकक्षायाः समापनं कुर्मः. Mहोदय, can you send this list of all the shlokas so that if you want to do 3 shlokas, I think we may have to come a little bit prepared. So I am using that Raghuvansham by dictionary by Mallinatha. M.R. Kale. Okay. Yeah. By M.R. Kale. He translated into English. Okay. So I am using as my basic reference for this, and after that I'm collecting the different shabdas and everything from different sources. Archives you will not get everything, but you will get the shlokas there. I have posted M.R. Kale's thing on the WhatsApp group, so you can find it there. धन्यवादः महोदय. अस्तु, अन्य कोऽपि प्रश्नः अस्ति वा?